हरि विष्णु के 108 नाम। ओम श्री विष्णवे नमः। ओम श्री परमात्मने नमः। ओम श्री विराट पुरुषाय नमः। ओम श्री क्षेत्र क्षेत्रज्ञाय नमः। ओम श्री केशवाय नमः। ओम श्री पुरुषोत्तमाय नमः। ओम श्री ईश्वराय नमः। ओम श्री ऋषिकेशाय नमः। ओम श्री पद्मनाभाय नमः। ओम श्री विश्वकर्मणे नमः। ओम श्री कृष्णाय नमः। ओम श्री प्रजापते नमः। ओम श्री हिरण्यागर्भाय नमः। ओम श्री सुरेशां नमः। ओम श्री सर्वदर्शने नमः। ओम श्री सर्वेश्वराय नमः। ओम श्री अच्युताय नमः। ओम श्री वासुदेवाय नमः। ओम श्री पुंडराक्षिकाय नमः। ओम श्री नरनारायण नमः। ओम श्री जनार्दनाय नमः। ओम श्री लोकाध्यक्षाय नमः। ओम श्री चतुर्भुजाय नमः। ओम श्री धर्माध्यक्षाय नमः। ओम श्री उपेंद्राय नमः। ओम श्री माधवाय नमः। ओम श्री महाबलाय नमः। ओम श्री गोविंदाय नमः। ओम श्री प्रजापते नमः। ओम श्री विश्वात्मने नमः। ओम श्री सहस्रक्षाय नमः। ओम श्री नारायणाय नमः। ओम श्री सिद्धसंकल्पाय नमः। ओम श्री महेंद्राय नमः। ओम श्री वामनाय नमः। ओम श्री अनंतजिते नमः। ओम श्री महाधीराय नमः। ओम श्री गरुड़ध्वजाय नमः। ओम श्री लक्ष्मीपते नमः। ओम श्री दामोदराय नमः। ओम श्री कमलापते नमः। ओम श्री परमेश्वराय नमः। ओम श्री धनेश्वराय नमः। ओम श्री मुकुंदाय नमः। ओम श्री आनंदाय नमः। ओम श्री सत्यधर्माय नमः। ओम श्री उपेंद्राय नमः। ओम श्री चक्रगदाधाराय नमः। ओम श्री भगवते नमः। ओम श्री शांतिदाय नमः। ओम श्री गोपते नमः। ओम श्री श्रीपते नमः। ओम श्री श्री हरे नमः। ओम श्री श्री रघुनाथाय नमः। ओम श्री कपिलेश्वराय नमः। ओम श्री वाराहाय नमः। ओम श्री नरसिंहाय नमः। ओम श्री रामाय नमः। ओम श्री हयग्रीवाय नमः। ओम श्री शोकनाशनाय नमः। ओम श्री विशुद्ध आत्मने नमः। ओम श्री केशवाय नमः। ओम श्री धनंजय नमः। ओम श्री ब्राह्मण प्रियाय नमः। ओम श्री श्री जदुश्रेष्ठाय नमः। ओम श्री लोकनाथाय नमः। ओम श्री भक्तवत्सलाय नमः। ओम श्री चतुर्मूर्ते नमः। ओम श्री एकपदे नमः। ओम श्री सुलोचनाय नमः। ओम श्री सर्वोत्तमुखाय नमः। ओम श्री सप्तबाहनाय नमः। ओम श्री वंशवदर्नवाय नमः। ओम श्री जोगिने नमः। ओम श्री धनुधाराय नमः। ओम श्री प्रीतिवर्धनाय नमः। ओम श्री प्रीतिवर्धनाय नमः। ॐ श्री अक्रूराय नमः। ॐ श्री दुःस्वप्ननाशनाय नमः। ॐ श्री भूभवे नमः। ॐ श्री प्राणदाय नमः। ॐ श्री देवकीनन्दनाय नमः। ॐ श्री शङ्खव्रते नमः। ॐ श्री सुरेशां नमः। ॐ श्री कमलनयनाय नमः। ॐ श्री जगद्गुरुवे नमः। ॐ श्री सनातन नमः। ॐ श्री सच्चिदानन्दनाय नमः। ॐ श्री द्वारकानाथाय नमः। ॐ श्री दानवेन्द्रविनाशकाय नमः। ॐ श्री दयानिधि नमः। ॐ श्री एकान्तमने नमः। ॐ श्री शत्रुजिते नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री जरामरणवर्जिताय नमः। ॐ श्री सर्वज्ञफलप्रदाय नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री यशोदानन्दनाय नमः। ॐ श्री परमधार्मिकाय नमः। ॐ श्री गरुडध्वजाय नमः। ॐ श्री प्रभे नमः। ॐ श्री लक्ष्मीकान्ताय नमः। ॐ श्री गगनसदृशमयाय नमः। ॐ श्री वामनाय नमः। ॐ श्री हंसाय नमः। ॐ श्री व्यासाय नमः। ॐ श्री प्रकटाय नमः।